रजनेतेन वरुडामित्रानयतु विद्वान् यतु वैः स जोषाः ते हि वस्वावसवा नास्ते अप्रवो व्रता रक्षन्ते विश्वाः ते अस्मभ्यम् शर्मजम् सन्नम्रता वर्त्येभ्यः बाधमाना अभद्मिषाः पिनः पथः सुभिता पोषा भगो वन्द्यासः उत नाधिजागो अग्राः पोषन् विष्णवे भजावः मधुमाता आरता यत मधुक्षरन्ति सिन्धवः माध्वे एर्नः सन्त्वाषधेः मधुरक्तमुतोषस मधुमत्पार्थिवं रजाः मधुद्योरस्तु नः पिता मधुमान्ना माध्येर्गावा भवन्तु नः शन्नामित्रः शं वरुणः शन्नाभवत्पर्यमा षण्ड शन्ना इन्द्र बृहस्पतिः